कोरोना रोगं नियन्त्रयितुं कोवैक्सीन् इत्यस्मै स्वीकृतेः अनन्तरं देशे टीकाकरणाभियानं प्रवर्तयिष्यते। स्वास्थ्यमन्त्रालयेन सूचितं यत् 10 दिवसेषु एव टीकाकरणाभियानस्य प्रारम्भो भवितुम् अर्हति। प्रशासनं च विधास्यति अन्तिमनिर्णयं। टीकाकरणप्रक्रियायै देशो वर्तते सन्नद्धः। कोविड ऐप इत्यस्य साहाय्यम् अपि स्वीकरिष्यते। स्वास्थ्यकर्मिभ्यः नावश्यकं पञ्जीकरणम्। गत षड्मासेषु प्रथमवारं देशे कोरोना रोगेण सक्रियजनानां संख्या अपचीय 32,000 लक्षमिता अभूत्। अनेन सहैव देशे कोविड-19 प्रत्यवाप्तमितिः 3.2% यावत् संवृत्ता। देशे नवीन कोरोना रोगेण च संक्रान्तजनानां संख्या समेध्य अभूत् 170मिता। कोविड रोगस्य नवीन विषाणु कारणात् ब्रिटेन देशस्य बोरिस जॉन्सनस्य भारतं प्रति यात्रा अवरुद्धा इति सूचनातन्त्रैः इदं ज्ञायते। गणतन्त्रदिवसे असौ आसीत् मुख्यातिथिः। जॉन्सन वर्येण भारतयात्राम् इमां स्थगयितुं खेदः प्रकटितः। विदेशमन्त्री एस जयशङ्करः श्रीलङ्कायाः 3-दिवसीययात्रायां वर्तते। अद्य मिलिष्यति श्रीलङ्कायाः राष्ट्रपतिनं प्रधानमन्त्रिणं च। विश्वस्मिन् विश्वे कोविड-19 एकस्मिन्नेव दिने 6.5 लक्षमितानि प्रकरणानि समक्षम् आगतानि। संक्रमणं नियन्त्रयितुं जर्मनी देशे सञ्चरणनिरोधः विवर्धितः। अमेरिकायाः जॉर्जियायां सीनेट् इत्यस्य पदद्वयम् अधिकृत्य अभूत् मतदानम्। अस्य च निर्णयो विधास्यति बहुमतम्। अभिवादये, अहमस्मि आशीषः। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे अस्मिन्। अथ वार्ताः। सीरम भारत संस्थानेन भारत बायोटेक संस्थानेन च प्रदत्तं संयुक्तवक्तव्यं। टीका विनिर्माणोत्पादन वितरणाय सम्मिल्य कार्याचरणं विधास्यते। एतदर्थं च विहितः संकल्पः। भारतीयानां विश्वस्मिन् विश्वे च लोकानां जीवितारक्षणं वर्तते अस्मदीयं लक्ष्यं। टीकाकरणस्य सुनिश्चितीकरणं च वर्तते अस्मदीयं कर्तव्यम्। कोविड-19 इति वैश्विक संक्रमणं विरुध्य भारतम् अनवरतं सफलताम् अधिगच्छति। सम्प्रति अस्मात् संक्रमणात् 6,70,099 लक्षसंख्याकाः जनाः स्वस्थीभूताः। अनेन सहैव देशे कोविड-19 प्रत्यवाप्तमितिः 3.2% यावत् संवृत्ता। विगते अहोरात्रे 39,000 जनाः एतत् संक्रमणं धूलीसात् कृतवन्तः। देशे 31,000 लक्षसंख्याकानि कोरोना प्रकरणानि सन्ति अवशिष्टानि। विगते अहोरात्रे 75,316 संख्याकाः जनाः संक्रमिताः सूच्यन्ते। भारतीय आयुर्विज्ञानानुसन्धान परिषद समसूचयत् यत् विगते अहोरात्रे प्रायः 9 लक्ष कोरोना प्रतिदर्श परीक्षणानि समनुष्ठितानि सन्ति। देशे साम्प्रतं यावत् 65,17 कोट्यधिकानि कोरोना प्रतिदर्श परीक्षणानि समनुष्ठितानि सन्ति। प्रधानमंत्री नरेंद्र मोदी अवादीत् यत् आत्मनिर्भर भारतं विनिर्मातुं वात्याधारितार्थ व्यवस्थायाः विस्तारो आवश्यकं प्रतिभाति। श्री मोदिना ह्यः दृश्यश्रव्यपरान्तर्जालीय माध्यमेन 50,400 किलोमीटर मिता कोच्चि मंगलूरु प्राकृतिक वाति प्रणालिका राष्ट्राय समर्पिता। अवसरेऽस्मिन् श्री मोदिना प्रत्यपादि यत् प्रशासनम् एकं राष्ट्रम् एकं वातिजालम् इत्येतन् माध्यमेन वात्याधारितार्थ व्यवस्थां विनिर्मातुम् ईहते। कोच्चि मंगलूरु प्राकृतिक वाति प्रणालिकायाः लोकार्पणम् अस्यां दिशि महत्वपूर्ण पदक्षेपो वर्तते। प्रणालिकेयं स्वच्छोर्जसं सुनिश्चेष्यति। Our government believes in an integrated approach for energy planning. Our energy agenda is all inclusive. Since 2014, we have brought in
various reforms across the oil and gas sector. These reforms cover exploration and production, natural gas marketing and distribution. We plan to achieve one nation, one gas grid. We also want to shift to gas-based economy. The use of natural gas has several environmental benefits. The government is taking policy initiative to increase the share of natural gas in India's energy basket from 6% to 15%. Crores of rupees would be invested in the oil and gas sector in this decade itself. Dedication of this Kochi-Mangaluru natural gas pipeline of GAIL is a part of our journey to move towards one nation, one gas grid. श्री मोदिना निगदितं च यत् विकासाय दृढसंकल्पो यदि विहितः तर्हि न किमपि लक्ष्यम् असम्भवम्। दर्शिताश्च वातिप्रणालिकायाः लाभाः। ऊर्जसम् अधिकृत्य प्रशासनस्य नीतिः समावेशीपरा वर्तते। सममेव च देशः एक राष्ट्रम् एकं वातिजालम् इति लक्ष्यं प्रति विवर्धते। अवधेयास्पदं तथ्यमिदं यत् कोच्चि मंगलुरु प्राकृतिक वाति प्रणालिकायाः निर्माणं गेल इंडिया समवायो विदधाति। प्रधानमंत्री नरेंद्र मोदी पुनरपि अवादीत् यत् भारतस्य लक्ष्यं न केवलम् उच्चस्तरीयोत्पाद निर्माणं वर्तते अपितु विश्वस्मिन् विश्वे स्वीयोत्पादेभ्यः हृदयानि अपि विजेतुम् ईहते भारतम्। आत्मनिर्भर भारतम् आलक्ष्य लिंक्डइन इत्यत्र सन्देशमाध्यमेन श्री मोदी अब्रवीत् यत् देशस्य लोकानां क्षमतायाः भारतं प्रति च विश्वसनीयतायाः कारणात् भारतीयोत्पादाः विश्वस्मिन् विश्वे तादात्म्यं संस्थापयिष्यन्ति। संसदीय कार्यमंत्री प्रहलाद जोशी अवादीत् यत् जनवरी मासस्य 29 दिनाङ्कात् संसदः आयव्यय सत्रं प्रारप्स्यते। अस्य च प्रथमो भागः फरवरी मासस्य 15 दिनाङ्के समाप्तिं गमिष्यति। 29th of January budget session will commence, and first part of it will conclude on 15th of February, and in the first half normally budget and president address will be there, and on discussion on president address and discussion on budget, and if there are any emergency bill or ordinance, that also we will prefer to take, and whatever the other issues, if at all, as it is normally in the first phase, in President's thanks-going motion to the President and the budget, anything can be discussed. And other than that, whatever necessary bills are there, government would like to take. प्रधानमंत्री केयर्स फंड ट्रस्ट इत्यमुना सार्वजनिक स्वास्थ्य सुविधाः प्रदातृभ्यः संस्थानेभ्यः मेडिकल ऑक्सीजन उत्पादन प्लांट इतिं संस्थापयितुम् 1,200 कोटि मितराशेः साहाय्यं प्रदत्तम्। उच्चतम न्यायालयेन राष्ट्रीय राजधान्यां निर्मीयमाणायै केन्द्रीय विस्टा परियोजनायै स्वीकृतिः प्रदत्ता। उच्चतम न्यायालयेन स्वीयं बहुमतपरं निर्णयं श्रावयता प्रोदितं यत् केन्द्रीय विस्टा परियोजनायै भूम्युपयोग परिवर्तनाय पर्यावरणानुमतिः अधिसूचना च नियमानुगुणमेव वर्तेते। शीर्षन्यायालयेन स्वीये निर्णये स्पष्टीकृतं यत् दिल्ली विकास प्राधिकरणाधिनियमान्तर्गतम् अधिकारप्रयोगः सम्यक्तया समनुष्ठितः, अपि च एतत् कृते पर्यावरणानुमतिपरा अनुशंसा अपि वैधरीत्या अनुपाल्यते। उच्चतम न्यायालयानुसारी निर्माणकार्यं समारब्धुं न्यास संरक्षण समित्याः अनुमतिः आवश्यकी अस्ति। इतः प्राक् उच्चतम न्यायालयेन गतमासस्य 7 दिनाङ्के नूतन संसद भवनस्य शिलान्यास समारोहं विधातुं स्वीयानुमतिः प्रदत्ता आसीत्। अवधेयं तथ्यमिदं यत् प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना 20,000 कोटि रूप्यकस्य नूतन संसद भवनस्य आधारो न्यस्तः अपि च भूमिपूजनं च व्यधायि। ब्रिटेन देशीयेन प्रधानमन्त्रिणा बोरिस जॉन्सन इत्यनेन
अस्य मासस्य अन्तिमे चरणे स्वीया भारतयात्रा स्थगिता। असौ दूरभाषमाध्यमेन प्रधानमन्त्रिणा मोदिना साकम् आलापयन् ब्रिटेनदेशे संक्रमणस्थितिं चर्चयत्। जॉन्सन वर्येण भारतयात्राम् इमां स्थगयितुं दुःखं प्रकटितम्। तेन सबलं व्याहृतं यत् ब्रिटेनदेशे राष्ट्रियागम निर्गम निरोधादेशस्थितिः वर्तते, अपि च कोविड-19 इति वैश्विकसंक्रमणस्य अभिनवरूपः जवीयस्या गत्या विवर्धते। अस्यां स्थितौ तेन स्वदेशे भवितव्यम्। अनेन हि सः देशाभ्यन्तरे संक्रमणं स्थितिं सूक्ष्मतया अवलोकयितुं समर्थो भविता। उभाभ्यामपि नेतृभ्यां द्विपाक्षिक सम्बन्धेषु परस्पर प्रतिबद्धता, भारत ब्रिटेनयोर्मध्ये सहयोगं यथावस्थं प्रवर्तयितुं सबलं प्रतिपादितम्। ब्रिटेनदेशीयेन प्रधानमन्त्रिणा जॉन्सन वर्येण स्पष्टीकृतं यत् G7 शिखरसम्मेलनात् प्राक् अपि च अस्य शताब्दस्य प्रथमे षाण्मासिके काले असौ भारतयात्रायै आशान्वितोऽस्ति। प्रधानमन्त्री मोदी अपि G7 इति शिखरोपवेशने सहभागं करिष्यति। भारतीय जीवन मूल्याधारितानि क्रीडनकानि संवर्धयितुम् ऐषमो टॉय कैथॉन इति क्रीडनक विनिर्माण महोत्सवः समारब्धः। प्रशासनं देशस्य क्रीडनकोद्योगं पूर्णतया स्वदेशीयं विधातुम् ऐच्छत्। एतदन्तर्गतं केन्द्रीय शिक्षा मन्त्रिणा रमेश पोखरियाल निशंकेन अपि च महिला बाल विकास मन्त्रिणा श्रीमती स्मृति ईरानिना ह्यः नवदिल्ल्याम् एतत् शताब्दीकः क्रीडनक विनिर्माणोत्सवः समारब्धः। अवधेयम् अस्ति यत् अस्य समारोहस्य प्रमुखोद्देश्यं वर्तते यत् भारतीय मूल्याधारितानि क्रीडनकानि निर्मिताः स्युः, यहि बालाः सकारात्मक व्यवहारं व्यापादयेयुः। शिक्षामन्त्रिणा प्रोदितं यत् एतद्धि आत्मनिर्भर भारताभियानाय महत्त्वपूर्णपरं निर्णयं सेत्स्यति। एतादृशानि क्रीडनकानि बालेषु भारतीयज्ञानं, विज्ञानं, संस्कृतिं प्रोत्साहितुं बृहद्भूमिकां विवर्धयिष्यन्ते। अवसरेऽस्मिन् श्रीमत्या ईरानिना प्रत्यपादि यत् ऐदं प्राथम्येन भविता यत् विद्यालयीयबालाः अभिनवचिन्तनाधारितानि क्रीडनकानि विनिर्मास्यन्ते। तया प्रोदितं यत् 80% क्रीडनकानि बहिष्ठात् आयाति क्रियन्ते। प्रशासनम् एतन्निध्याय स्वदेशीयं क्रीडनकोद्योगं संवर्धयितुम् अस्मिन् क्षेत्रे आत्मनिर्भरताम् आपादयितुं च ऐच्छत्। क्रीडनकोत्सवे अस्मिन् अल्पमूल्यात्मकानि पर्यावरणाधारितानि च क्रीडनकानि विनिर्मास्यन्ते। क्रीडनकोत्सवः अयम् अस्य मासस्य 23 दिनाङ्कात् 25 दिनाङ्कं यावत् आयोक्ष्यते। इयं हि अन्तर्जालमाध्यमेन क्रीडनकनिर्माणप्रक्रिया वर्तते, किन्तु वास्तविकतया क्रीडनकं विनिर्माणाय एव अस्ति। अस्मिन् क्रीडनकविनिर्माणे नवविषयाः, त्रयः स्तराः च भवितारः। अवधेयं तथ्यमिदं यत् ऐषमः क्रीडनकोत्सवो अयं 6 मन्त्रालयानां सामूहिकप्रयासो विद्यते। वार्ता संस्करणम् एतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।